శ్రీ శివశంకర స్తోత్రం పఠిస్తున్నవారు బాలసుబ్రహ్మణ్యం కలవలపల్లి अतिभीषणकटुभाषणयमकिङ्करपटली कृतताडनपरिपीडनमरणागमसमये उमया सह मम चेतशियमशासननिवसन् शिवशङ्कर शिवशङ्कर हर मे हर दुरितम् असदिन्द्रियविषयोदयसुखत्सात्कृतसुकृतेः परदूषण परिमोक्षण कृतपातकविकृतेः शमनानन भवकानन निरतेर्भव शरणं शिवशङ्कर शिवशङ्कर हर मे हर दुरितम् विषयाभिधिशायुतपि सितायित सुखतो मकरायित गतिसंश्रुतिकृतसाहसविपदं परमालय परिपालय परितापितमनिशं शिवशङ्कर शिवशङ्कर हर मे हर दयिता मम दुहिता मम जननी मम जनको मम कल्पितमतिसन्तति कुरु भूमिषु निरतं गिरिजासखजनिता सुखवसतिं कुरु सुखिनं शिवशङ्कर शिवशङ्कर हर मे हारा शिव पूजन निरते अभितो दृशमिदमीदृशमहमावह इति हा गजकच्छप जनितश्रमविमलीकुरु सुमतिं शिवशङ्कर शिवशङ्करहर मे हर दुरितम् त्वयि तिष्ठति हृदये वसुमार्गणकृपणे क्षणमनसा शिवविमुखम् अकृताहिकमसुपोषकमवताद्गिरिसुतया शिवशङ्कर शिवशङ्कर हर मे हर दुरितम् पितराविति सुखदाविति शिशुनाकृतहृदयो शिवया हृतभयके हृदिजनितं तव सुकृतम् इति मे शिवहृदयं भवतात्तव भवता दया शिवशङ्करशिवशङ्करहर मे हर दुरितम् शरणागतभरणाश्रितकरुणामृतजलधे शरणं तव चरणौ शिव मम संसृतिवसतेः परिचिन्मय जगदामय भिषजेन तिरवतात् शिवशङ्कर शिवशङ्कर हर मे हर दुरितम् विविधादिभिः अतिभीतिभिः अकृताधिकसुकृतं शतकोटिषु नरकादिषु हतपातकविवशं मृडमावव मृडमामव सुकृती भव शिवया सह कृपया शिवशङ्करशिवशङ्कर हर मे हर दुरितम् गरलासन कमलासन विनुता कमलापतिनयनार्चितकरुणाकृतिचरिणा करुणाकरमुनिसेवित भव सागरहरुणा शिवशङ्करशिवशङ्कर हर मे हर दुरितम् विजितेन्द्रियविबुधार्चितविमलाम्बुजचरिणा भवनाशन भयनाशन भजिताङ्गितहृदया फणिभूषणमुनिवेशण मदनान्तकशरणं शिवशङ्कर शिवशङ्कर हर मेहर दुरितं त्रिपुरान्तकत्रितसेश्वर त्रिगुणात्मकशम्भो वृषवाहनविषदूषणपतितोद्धरशरणं कनकासनकनकाम्बरकलिनाशनशरणं शिवशङ्कर शिवशङ्कर हर मे हर दुरितं शिवशङ्कर शिवशङ्कर हर मे हर दुरितम् इति श्रीशिवशङ्करस्तोत्रम्